श्री हरये नमः श्री हरये नमः गोपिका जीवन स्मरणम्। श्री सुगव उवाचे एवं हुतस्वदगणी भगवान हरिदीश्वर तेषाम आविरभूद्राजन सहस्रार्कोदय द्युतिः तेनैव मकसा सर्वे देवाः प्रतिहते क्षणः नापश्यन् कं द्विजघाक्षोणिम् आत्मानं सकुतो विभुम् विरिञ्चो भगवान् दृष्ट्वा सह सर्वेण तां तनुम् स्वच्छां मरगदश्यामां कञ्चगद्भारुणेक्षणां तप्तहेमावदातेन लसत्कौशेयमाससा प्रसन्नचारु सर्वाङ्गीं सुमुखीं सुन्दरभ्रुवम् महामणिकिरीटेन केयूराभ्यां च भूषिताम् कर्णाभरण निर्बाधकपोलश्रीमुखाम्बुदाम् काञ्चीकलापवलय हारनूपुरशोभिताम् कौस्तुभाभरणां लक्ष्मीं विभ्रतीं वनमालिनीं सुदर्शनाधिभिः स्वास्त्रिः मूर्तिमद्भिरुवासितां तुष्टावदेवप्रवरः स सर्वः पुरुषः पुरुषं परम् सर्वामरगणैः साकं सर्वाङ्गैः अवनिङ्गतैः ब्रह्मोवाचे अजातजन्मस्थितिसंयमाय अगुणाय निर्वाणसुखार्णवाय अणोरणिम्णे अपरिगण्यधाम्ने महानुभावाय नमो नमस्ते गे रूपं तवैदत्पुरुषर्षभेद्यं श्रेयोऽर्थिभिः वैदिकतान्त्रिकेण योगेन धातः सकनस्त्रिलोकानि पश्याम्यमुष्मिन्मुख विश्वमूर्तौ त्वय्यग्रगासी त्वयि मध्यगासी त्वय्यन्त आसीदिदमात्मतन्त्रे त्वमादिरन्तो जगतोऽस्य मध्यं घटस्य मृत्स्नेव परःपरस्वात् त्वं मागजात्पाशगजा स्वगेतं निर्माय विश्वं वदनोप्रविष्टः पश्यन्ति युक्ता मनसा मनीषिणो गुणव्यवायोऽप्यगुणं विपश्चितः यथाग्निमेतस्य अमृतं च घोषु भुव्यन्नमम्बूद्यमने च वृत्तिं योगैर्मनुष्या अधियं दिहि त्वां गुणेषु बुद्ध्या कवचो वदन्ति तं त्वां वयं नाथ समुज्जिघानं सरोजनाभात् चिरेप्सितार्थुङ्गुं दृष्ट्वा गता निर्वृतिमध्ये सर्वे गजावदार्ता इह इव गाङ्गमं दगा सयित्थं विदत्स्वाखिल सत्त्वं विदत्स्वाखिल लोकपाला वयं यदर्थः तव पादमूलं समागतास्ते बहिरन्तरात्मन् किं वा अन्ये विज्ञाप्यमशेषसाक्षिणः अहङ्गिरित्रिश्च सुरादयोजे दक्षादयोऽग्नेरिव केतवस्ते किं वा विदामे स पृथक् विभाता विधत्वसंनो द्विजदेवमन्त्रम् श्रीसुग उवाच एवं विरिञ्चयात् विरिञ्चाधिविरीडितस्तते विज्ञागतेषां हृदयं तथैव जगादचीमूतगभीरया गिरा बध्वाञ्जलीं बद्धाञ्जलीं संवृतये सर्वे कारकान् एकदेवेश्वरस्तस्मिन् सुरकार्ये सुरेश्वरः विहर्तुकामस्तानाकसमुद्रोन्मथनादिभिः श्रीभगवानुवाच हन्तब्रह्मन्नघो सम्भोगे देवा मम भाषितुम् शृणुदावहिता सर्वे श्रेयो वस्याद् यथा सुराः यातदावद दानवदैतेजिः तावा तावत् सन्धिः विधीयताम् कालेनानुगृहीतैस्तिः यद्यत्वो भव आत्मनः आरयोऽपि सन्देहः सति कार्यार्थगौरवे अखिमूषकवत् देवाः अर्थस्य पदवीङ्गतैः अमृतोत्पादने यत्नः क्रियताम् अविलम्बितम् यस्य पीतस्य बीजन्तुः मृत्युग्रस्तो आमरो भवेत् क्षिप्त्वा क्षीरोजतौ सर्वा वीरतृणलतौषधीः मन्थानं मन्तरं कृत्वा नेत्रं कृत्वा तु वासुहिम् सहाजेन मजा देवा निर्मन्थध्वं रतन्द्रिताः क्लेशपादो भविष्यं दैत्यायूजं फलग्रहाः यूजं फलनबोधत्वं यदिच्छं यसुराः सुरः न संरम्भेण सिद्धिं सर्वेऽर्थः सान्त्वया यथा न भेतव्यं कालकूटात् विषाज्जलधि संसवाते लोभः कार्यो नवो जातु रोषः कामस्तु वस्तुषु श्रीसुग उवाचे इति देवान् समादिश्ये भगवान् पुरुषेश्वरः पुरुषोत्तमः तेषामन्तर्भदे राजन्नि स्वच्छन्दगतिरीश्वरः अवतस्मै भगवते नमस्कृत्य पितामकः भवस्ते जग्मधुः स्वं स्वं धामय उभेयुः बलिं सुराः दृष्ट्वारीन प्रसंयत्तान् जातक्षोभान् समाजकान् न्यषेदत् दैत्यराट् श्लोक्यः सन्धिविग्रहकालविथ् तं वैरोचनिमासीनं गुप्तं चासुरजोधवी शिजा परमया दुष्टं द्विताशेष उपागमन्ने महेन्द्रसक्षणया वाचा सान्त्वयित्वा महामतिः
अब्दुभाषपतत्सर्वं दीक्षितं पुरुषोत्तमात् तदरोचित दैत्यस्य तत्राण्ये असुराधिपाः सन्दरो अरिष्टनेमिश्च गेते त्रिपुरवासिनः ततो देवासुराः कृत्वा संविदं कृपसौकृताः उद्यमं धर्मं दुक्रुः अमृतार्थे परं दव पदस्ते मन्दरगिरिम् ओजसोत्पाट्य दुर्मदः नदन्त उदधिं निन्युः शक्तः परिगमागवः दूरभारोद्रगस्रान्तः सक्रवैरोजनाद्जः अपारयन्तस्तम् वोढुम् दिवसा विजगुः पथि निपतं स गिरिस्तत्रे बहूनामरदारवाणि चूर्णयामासमगता भारेण कनकाचलः ताम् तथा भग्नमनसः भग्नबाहूरुकन्धराणि विज्ञाय भगवान् तत्र बभूव गरुडध्वजः गिरिपात विनिष्पिष्टान् विलोक्य अमरदानवान् ईक्षया जीवयामास निर्जनानिन्द्रणान्यथा गिरिं चारोप्य गरुडे हस्ते नैकेन लीलया आरुह्ये प्रगजावद्धिं सुरासुरगणैर्वृतः अवरूप्य गिरिं स्कन्धात् सुवर्णः पततां वरः गजौ जलान्त उत्सृज्य हरिणास विसर्जितः श्रीहरिः।